ध्यायेत् नीलं शनिं घोरं त्रिपुरारिं त्रिदण्डिकं खड्गहस्ते दधानं तं वामदक्षिणयो कृमा ग्रथोपरि गतं शुष्कं दीर्घागं काललोचनं महाकालं शनिं शम्भुं त्रिपुरारिं त्रिलोचनं महोग्रं क्रूरकर्माणं देवदेवं शनिश्चरं चतुर्भुजे सूरसुता प्रशान्तः योगीश्वरम् ॐ ह्रीं श्रीं कालरूपीं नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधाधारे शम्भुजताय ते नमः। ॐ नमः कालशरीराय कालनुत्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वे नमः। ॐ अखण्डदण्डमानाय त्वनाघन्ताय वे नमः। कालदेवाय कालाय कालकालाय ते नमः। ॐ निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ॐ दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ॐ कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ॐ हर्तारं ग्रहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ॐ सर्वेषामेव भूतानां सुखदां शान्तिमव्ययम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ॐ कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ॐ अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ॐ कालरूपेण संसारं भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ॐ दुनरीक्षयं स्थूलरामं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्
ॐ ग्रहाणं ग्रहभूतं च सर्वग्रहनिवारणम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ॐ कालस्य वशिगा सर्वे कालकस्यचित्तवशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम् ॐ कालदेव जगत् सर्वं काल एव विलीयते कालरूपं स्वयं शम्भो कालात्मा ग्रहदेवता कालात्मा ग्रहदेवता इति श्री महाकाल शनि मृत्युंजय स्तोत्रम् सम्पूर्णम्।